ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र शैशिकेषु तद्धितेषु शैशिकप्रकरणं पठन्तः स्मः। शैशिकप्रकरणस्यास्य अस्माकं क्रमे तत्र 18 पाठः गतपाठः प्रवृत्तः। तस्मिन् 18 पाठे वयं सर्वादौ तत्र सूत्रं पठितवन्तः। सुसर्वार्धात् जनपदस्य तस्मिन् सूत्रे अपि यानि उदाहरणानि अवशिष्टानि तानि अस्माभिः दृष्टानि। तत्र सुपाञ्चालकः इति उदाहरणं तु पूर्वं साधितमेव आसीत् गतपाठे तावत् सर्वपाञ्चालकः अर्धपाञ्चालकः इति एतद्रूपद्वयम् अस्माभिः साधितं। ततश्च तत्र नाम एकं वार्तिकं पठितं सुसर्वार्धदिक्छब्देभ्यो जनपदस्य इति। नाम सुसर्वार्धात् जनपदस्य इत्यत्र प्रत्ययविधौ तदन्तविधेः प्रतिषेधः वक्तव्यः इति वार्तिकम् उपस्थितं भवति। तस्य वार्तिकस्यापि निषेधविधायकं वार्तिकम् इदं सुसर्वार्धात् दिक्छब्देभ्यो जनपदस्य। अतः तत्र जनपदवाचकान्तात् अपि शब्दात् तत्र उञ् इति प्रत्ययः भवितुम् अर्हति। अवृद्धादपि बहुवचनविषयात् यच्च जनपदतदबध्योश्च इत्यत्र अधिकारे पठितं भवति सूत्रम् इति विषयः पठितः। तदनन्तरं सूत्रं पठितम् अस्माभिः दिशो मद्राणाम् इति। तस्य च दिग्वाचकात् जनपदवाचिनः वृद्धिः भवति इति तत्र अर्थः अस्माभिः दृष्टः। नाम एवं नाम तत्र यद्यपि गतसूत्रं यद् वर्तते सुसर्वार्धात् जनपदस्य तत्तु उत्तरपदवृद्धिविधायकं। यथा उत्तरपदवृद्धिप्रसङ्गे वयं तत्र स्मः। तदन्तविधिः विधायकं यद् वार्तिकं सुसर्वार्धात् दिक्छब्देभ्यो जनपदस्य तत्तु जनपदवाचकान्तादपि वुञ् भवतु इति तदर्थं। यद्यपि सूत्रेण सह तस्य सम्बन्धः वर्तते, अतः कृत्वा एव प्रकृतेः तस्य अत्र पाठः कृतः वर्तते। तद् वार्तिकम् अत्र आगत्य पठितं। तत्सर्वम् अस्माभिः गतपाठे स्पष्टीकृतं। तदनन्तरं दिशो मद्राणां तत्र उदाहरणं पूर्वपाञ्चालकः इति दृष्टं। प्रत्युदाहरणं तु पौरपञ्चालः इति दृष्टं। पौरमद्रः इत्यपि दृष्टं। किञ्च एकमेव सूत्रद्वयस्य एकमेव सूत्रं खलु कर्तुं शक्यते स्म। कुतः नाम सुसर्वार्धदिशो जनपदस्यामद्राणां कुतः सूत्रद्वयं कृतं, कुतः एकस्य एव सूत्रस्य योगविभागः कृतः इति चेत् तत्र उक्तम् उत्तरार्थः। नाम प्राचाङ्ग्रामनगराणाम् इत्यत्र दिशः एव अनुवर्तनं यथा स्यात् तदर्थम् अयं योगविभागः कृतः वर्तते इति तत्र उक्तम्। एवं किल। ततश्च प्राचाङ्ग्रामनगराणाम् इति सूत्रं पठितमेव। दिशः परेषां ग्रामवाचिनां नगरवाचिनां चाङ्गानाम् अवयवस्य च वृद्धिः भवति इति तस्य अर्थः दृष्ट एव। पूर्वेषु कामशम्यां भवः पूर्वैषु कामशमः भवति इति उदाहरणम् अपि अस्माभिः तत्र साधितमेव। ततश्च तत्र पूर्वपाटलिपुत्रकः इति नगरार्थे तत्र उदाहरणं दृष्टं, ग्रामार्थे तु पूर्वैषु कामशमी इति दृष्टं, पूर्वैषु कामशमः इति दृष्टं। ततः परं पूर्वाह्णः वराह्णः आर्द्रामूलप्रदोषावस्कराद्वन् इति सूत्रं पठितं। तस्य पूर्वाह्णकः, अपराह्णकः, आर्द्रकः, मूलकः, प्रदोषकः, अवस्करः इत्यादीनि क्रमशः उदाहरणानि तत्र अस्माभिः साधितानि।
ततः परं गतपाठस्य अन्तिमं सूत्रम् अस्माभिः पठितं। गतपाठे अन्तिमं पठितं पतः पथः पन्थ च नाम चतुर्थाध्याये वयं पुनः प्रविष्टवन्तः स्मः पूर्वाणः वराणः आर्द्रादि इत्यादि सूत्रादारभ्य। तत्र पतः पन्थ च नाम तदेव तत्र नाम वुन् प्रत्ययः अपि एतेन भवति। अपि च पथिन् इति शब्दस्य स्थाने पन्थ इति अकारान्तः आदेशोऽपि भवति। सम्यक्। उन् च प्रत्ययः अत्र जातार्थे भवति, अतः पन्थकः इति रूपम् अस्माभिः साधितम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत् पथः पन्थ च पथिन् शब्दात् वुन् स्यात् प्रकृतेः पन्थादेशश्च इति एतावान् विषयः तत्र अस्माभिः पठितः। अधुना अस्माभिः अग्रिमं सूत्रं तत्र वर्तते पठनीयं। तच्च सूत्रं भवति एवम्। अमावास्याया वा इति सूत्रस्य पदच्छेदः कार्यः। अमावास्यायाः इति पञ्चमी विभक्तेः एकवचनं भवति। अमावास्या इति आकारान्तस्य शब्दस्य वा इति अव्ययं भवति। समीचीनं। प्रकृते पूर्वाणः वराणः आर्द्रा मूलपुरदोषावस्कराद् वुन् इत्यस्मात् सूत्रात् वुन् इत्यनुवर्तते। तत्र जातः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद् वा शेषे इति सर्वमपि अत्र लभ्यते, अधिक्रियते। आम्, मूले सूत्रार्थः नोक्तः। व्याख्याता किं कथयति तत् पश्यन्तु। उनिति शेषः अर्थात् अमावास्या इति खलु शब्दः यः वर्तते आकारान्तः, तस्मात् शब्दात् अमावास्यायां जातः इत्यस्मिन् अर्थे वुन् इति प्रत्ययः भवति। सप्तम्यन्तात् वुन् इति प्रत्ययः भवति, विकल्पेन भवति इति तस्य अर्थः। यथा वा इत्यपि अस्ति खलु सूत्रे वा इति, तर्हि पक्षे किं भवति इति चेत् व्याख्याता कथयति पक्षे सन्धिवेलादित्यादण् सन्धिवेलादित्वादण् सन्धिवेलादित्वात् अण् भवति इति। किं तत् सूत्रं सन्धिवेलाद्युतुनक्षत्रेभ्योऽण् इति। सम्यक्। उदाहरणं किम् अमावास्यकः आमावास्यकः इति उदाहरणद्वयं तत्र साध्यते। समीचीनं। तर्हि कथं विग्रहः अमावास्यायां जातः अमावास्या इति सप्तम्यन्तात् अमावास्याया वा एतेन वुन् अमावास्या वु अकादेशः अमावास्या अक यस्य चैतन्येन आकारलोपः अमावास्य अक अमावास्यक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति अमावास्यकः इति रूपं सिद्ध्यति। पक्षे नाम सन्धिवेलाज्जितुनक्षत्रेभ्योऽण् इत्यनेन अण् भवति, तत्र तु आमावास्यः इति रूपं भवति। तत्र अमावास्या इति शब्दात् अण् आदिवृद्धिः आलोपः एवं किल आमावास्य आमावास्य सुप्रत्ययः सस्य ऋत्वे विसर्गे सति आमावास्यः इति रूपं तत्र सिद्धं भवति। व्याख्याता किं कथयति तत् पश्यामः। एकदेशविकृतन्यायात् अमावस्या शब्दादप्ययं विधिः। एकः शब्दः अमावास्या इति, एकः शब्दः अमावस्या इति।
नाम पकारात् परतः एकत्र अकारः न श्रूयते, एवं किल? तर्हि अमावस्या इति शब्दादपि अयं विधिः भवति। कुतः? एकदेशविकृतमनन्यवत्, एकदेशः विकृतश्चेत् अनन्यवत् नाम अन्यवत् न भवति। आम्, अमावास्या इत्यपि शब्दो भवति, अमावस्या इत्यपि शब्दो भवति, उभयविधः रीत्यापि शब्दः भवति। तस्य कथं सिद्धिः भवति तत्सर्वम् अग्रे पठिष्यते। समीचीनम्। अतः अमावस्यकः इति ऊनः पक्षे रूपम्, अमावस्यः इति अणः पक्षे इतोपि एकं रूपम् आहत्य 4 रूपाणि अत्र सम्भवन्ति इति व्याख्यातुः अभिमतम्। एवं किल? अपि च अमावास्याया वा इति सूत्रारम्भेण अस्माकं 19 पाठः अपि अस्य प्रकरणस्य आरब्धः भवति। तदपि अस्माभिः स्मर्तव्यम्। भवतु, एकं सूत्रं पठितम्। इदानीम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं वर्तते अच। तत्र अ इति प्रथमं पदं, प्रथमाविभक्तेः एकवचनं तत्र भवति, तस्य लोपः कृतः भवति। यथा अ आ इति पठितं खलु, तद्वत् अच च इति तु अव्ययं वर्तते। नाम अ इत्यत्र यथा विभक्तिलोपव्यवस्था पठिता अथवा तत्र तत्र सूत्रेषु वयं पश्यामः एव, तद्वत् प्रकृते अपि इत्यर्थः। समीचीनम्। प्रकृतसूत्रं प्रति तत्र जातः इति अनुवर्तते। अमावास्याया वा इत्यस्मात् सूत्रात् अमावास्या इत्यपि अनुवर्तते। सम्यक्। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्यपि तत्र अनुवर्तते। सम्यक्। कः अर्थः इति चेत्, नाम अमावास्या इति यः शब्दः, एकदेशविकृतन्यायेन अमावस्या इति च यः शब्दः, तस्मात् सप्तम्यन्तात् जातः इत्यस्मिन् अर्थे अ इति प्रत्ययोऽपि भवति इत्यर्थः। सम्यक्। अप्रत्ययपक्षे आदिवृद्धिः न भविष्यति तावदेव इत्येव विशेषः। किं रूपम्? अमावास्यः इति रूपम्। अमावास्यायां जातः इत्यस्मिन् अर्थे अमावस्या इत्यनेन अप्रत्ययः, अमावास्या इत्यनेन अप्रत्ययः, ततः यस्य च इत्यनेन आलोपः, अमावास्या सुप्रत्ययः सस्य रुत्वे विसर्गे सति अमावास्यः इति रूपं भवति तत्र सिद्धम्। सम्यक्। ततः तत्र आम्, यत्र अमावस्य इति शब्दः एकदेशविकृतन्यायेन तत्र अमावस्यः इत्यपि रूपं सिद्धं। तर्हि अमावास्यायां जातः इत्यस्मिन् अर्थे आहत्य कति रूपाणि? 6 रूपाणि खलु लभ्यन्ते। अमावास्यकः, अमावस्यकः, आमावास्यः, आमावस्यः, अमावास्यः, अमावस्यः, एवं रीत्या रूपाणि लभ्यन्ते। समीचीनम्। कश्चन विशेषः अत्र अस्माभिः पठितः, एतत् सूत्रगतः। इदानीम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवति एवं। कथं? सिन्ध्वपकराभ्यां कन्। सूत्रे 2 पदे स्तः। सिन्ध्वपकराभ्यां पञ्चमी विभक्तेः द्विवचनं भवति। कन् इति तु प्रथमान्तं, प्रथमाविभक्तेः एकवचनं भवति कन् इत्यत्र। तत्र सिन्धुश्च अपकरश्च, सिन्ध्वपकरौ ताभ्यां सिन्ध्वपकराभ्याम् इति पञ्चमी विभक्तिस्तु उक्ता एव, परन्तु अत्र एवं रीत्या इतरेतरयोगद्वन्द्वः अवगन्तव्यः। सम्यक्।
तत्र जातः इति अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद् वा शेषे इति अपि सर्वं प्रकृते अनुवर्तते। सम्यक्। कः अर्थः? मूले अर्थः नोक्तः। गतसूत्रे किञ्चित् व्याख्यामय, यद्यपि व्याख्या गतः विषयः उक्तः, परन्तु व्याख्याया पङ्क्तिः न पठिता। किमुक्तम्? अ इति लुप्तप्रथमाकम् अमावास्याशब्दात् अकारः अकारः प्रत्ययोऽपि इत्यर्थः। आदिवृद्ध्यभावः प्रयोजनम्। अस्तु, किमपि न, तत्प्रकारान्तरेण उक्तमेव। अस्तु, प्रकृते एव भवामः। आम्, सिन्ध्वपकराभ्यां च इत्यस्य सिन्ध्वपकराभ्यां कन् इत्यस्य मूले तु सूत्रार्थः न उक्तः सामान्यत्वात्। व्याख्यातापि उदाहरणे प्रविष्टः साक्षात्, अतः सूत्रार्थः अस्माभिः अवश्यं चिन्तनीयः। कः सूत्रार्थः? नाम सिन्धु इति शब्दात् अपकर इति च शब्दात् सप्तम्यन्तात् तत्र जातः इत्यस्मिन् अर्थे कन् इति प्रत्ययः भवति। सम्यक्। तत्र उदाह्रियते सिन्धुकः। कथं विग्रहः? व्याख्यात्र उच्यते सिन्धौ जातः इति अर्थः। कस्य? सिन्धुकः। सिन्धौ जातः इति सिन्धु इति शब्दात् सप्तम्यन्तात् कन् प्रत्ययः, तस्य क इति अवशिष्यते। अतः सिन्धुक सिन्धुक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति सिन्धुकः इति रूपं तत्र भवति सिद्धं। सम्यक्। तत्र अग्रे कथयति कच्छाद्यणि मनुष्य वुञ् च प्राप्ते। नाम कच्छादिभ्यश्च इति अणि व्याख्याता कथयति इति अणि मनुष्यतस्थयोर्च नैव मनुष्यतस्थयोर्वुञ् इत्यस्ति सूत्रं। मनुष्यतस्थयोश्च इति नास्ति खलु सूत्रं। मनुष्यतस्थयोर्वुञ् इत्येव खलु अस्ति सूत्रम्। अतः इति वुञ् च प्राप्ते अयं कन् विधिः इत्यर्थः। अयं कन् विधीयते इति एवं खलु। तदेव कच्छादिभ्यश्च नाम कच्छादिगणे पठितः अयं शब्दः कः? सिन्धुः। अतः तेन अत्र प्रकृते अण् प्राप्तः, परन्तु जातार्थे अण् नापेक्षितः, परन्तु तत्र कनेव अपेक्षितः। अपि च मनुष्यतस्थयोर्वुञ् इत्यनेन वुञ् प्राप्तः, सोऽपि नापेक्षितः। अतः प्रकृते कनेव भवति इति। तर्हि अग्रिमम् उदाहरणं तत्र उच्यते अपकरकः इति। तत्र अपकरकः नाम कः? कथं विग्रहः? अपकरे जातः इति कथयति। एवं किल। तत्र कथयति अग्रे सिन्ध्वपकरा नैव, ततः पूर्वं किं कथयति? अपकरे जातः अणि प्राप्तः, औत्सर्गिके अणि प्राप्ते इति कथयति। इति शेषः। नाम औत्सर्गिकः अण् केन प्राप्तः भवति? तत्र जातः इत्यनेन, प्राग्दीव्यतोण् इत्यनेन उत्सर्गः बोधितः अस्ति खलु पूर्वं। सः अण् अत्र प्राप्तः भवति। क्व? अपकर इति शब्दात्, परन्तु तत्प्रबाध्य प्रकृते कनेव भवति। अतः अपकरकः इति रूपं सिद्धं भवति। तर्हि अपकरे जातः अपकरकः। एवं खलु। अपकर नामके देशे यः उत्पन्नः सः अपकरकः। गते उदाहरणे तु कच्छादिभ्यश्च इत्यनेन अण् मनुष्यतस्थयोर्वुञ् इत्यनेन च वुञ् प्राप्तः भवति इति पूर्वविवरणस्य सम्बन्धः प्राक्तन उदाहरणेन औत्सर्गिके अणि प्राप्ते इत्यस्य च वचनस्य सम्बन्धः अपकरकः इत्यनेन उदाहरणेन सह च बोध्यः। सम्यक्।
एवम् अस्ति अत्र कश्चन विशेषः। किं कथयति? अणिप्राप्ते कन्विधिरिति शेषः, नाम अणिप्राप्ते सति कन्विधानं क्रियते, नाम अणं तमणं नाम उत्सर्गाणं प्रबाध्य प्रकृते कन् इति प्रत्ययः प्रवर्तते इत्यर्थः। सम्यक्। ततः अग्रिमं सूत्रम् अस्माभिः पठ्यते। अस्मिन् सूत्रे तु एतावानेव विशेषः आसीत्। अग्रिमं सूत्रं वर्तते एवम् अणयं च इति। अणयं प्रथमाविभक्तेः द्विवचनान्तं रूपं भवति। च इति तत्र अव्ययपदं भवति। अणच ऐञ्च अणयं तयोः नैव अणच ऐञ्च अणयं तावदेव प्रथमाविभक्तेः द्विवचनमित्युक्तमेव। प्रकृतसूत्रं प्रति सिन्ध्वपकराभ्यां कन् इत्यस्मात् सूत्रात् सिन्ध्वपकराभ्याम् इति अनुवर्तते। ततः तत्र जातः इति सूत्रमत्र लभ्यते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्विताः समर्थानां प्रथमाद्वा इति सर्वमपि प्रकृते लभ्यते। शेषे इत्यस्य अधिकारः तु वर्तते एव। सूत्रार्थः द्रष्टव्यः। किं कथ्यते? मूले तु उक्तं क्रमात् स्तः, अणयौ च क्रमात् स्तः उच्यते। अग्रे किं सिन्ध्वपकराभ्यां, नाम सिन्धु इति शब्दात् अण इत्यपि भवति, अञ् इत्यपि भवति। नाम तत्र यथासङ्ख्यमनुदेशसमानम् इति परिभाषापरात् यथासङ्ख्यम् अनयोः प्रत्यययोः प्रवृत्तिः तत्र अस्माभिः अवगन्तव्या। सम्यक्। तर्हि नाम सिन्धुशब्दात् अण इत्यपि भवति, अपि च अपकरशब्दात् अञ् इत्यपि भवति इत्यर्थः। किमुदाहरणं? सिन्धुषु जातः सैन्धवः इत्यपि भवति, एवं खलु? अथवा सिन्धौ जातः, एवम् अपकरे जातः आपकरः इत्यपि भवति। तर्हि पश्यन्तु, सिन्धुकः सैन्धवः, अपकरः आपकरः, एवं रीत्या तत्र प्रत्ययभेदेन समाने एव अर्थे रूपभेदः सूत्रद्वयेन दृश्यते। सिन्धुपकराभ्यां कन् अणयौ च इत्यनेन च। सम्यक्। एतावानेव विशेषः एतत् सूत्रगतः भवति। ततः अग्रिमं सूत्रं वयम् अधुना प्रविशामः। अग्रिमं च सूत्रं भवति एवं शविष्ठा फल्गुन्यनुराधा स्वातितिष्य पुनर्वसु हस्तविशाखाषाढा बहुला लुकु इति। इदानीं लुक् आरब्धः। इतः कैश्चित् सूत्रैः तत्र लुग् वक्ष्यते। समीचीनं। पदच्छेदः द्रष्टव्यः। तत्र प्रथमं पदं भवति शविष्ठा फल्गुन्यनुराधा स्वातितिष्य पुनर्वसु हस्तविशाखाषाढा बहुलात् इति पञ्चमी विभक्तेः एकवचनं भवति। लुक् इति प्रथमान्तं पदं तत्र भवति। कथं विग्रहः कर्तव्यः प्रथमपदस्य? श्रोतव्यं। शविष्ठा च फल्गुन्यौ च अनुराधे च स्वातिश्च तिष्यश्च पुनर्वसु च हस्तश्च विशाखा च आषाढा च बहुला च, एवं खलु? शविष्ठा फल्गुन्यनुराधः स्वातितिष्य पुनर्वसु हस्तविशाखाषाढः बहुलं। तस्मात् शविष्ठा फल्गुन्यनुराधः स्वातितिष्य पुनर्वसु हस्तविशाखाषाढः बहुलात् इति समाहारद्वन्द्वः भवति। अतः एव नपुंसकलिङ्गे एकवचने च इदं पदं तत्र श्रूयते। सम्यक्। ततः अग्रे उच्यते
नाम सूत्रार्थः कर्तव्यः। तदर्थं किं किम् अनुवर्तते तत् खलु द्रष्टव्यं। तत्र जातः इति लभ्यते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे। एतत् सर्वमपि प्रकृते लभ्यते। समीचीनम्। अर्थः इदानीं सूत्रस्य द्रष्टव्यः। मूले कथयति, ततः पूर्वं व्याख्याता किमपि कथयति वा? कथयति। किं पश्यन्तु। न मूले किमुक्तम्? एभ्यः। नाम एभ्यः इत्यस्यैव अर्थं कथयति व्याख्याता। किं कथयति? श्रविष्ठा फल्गुनी अनुराधः स्वाति तिष्य पुनर्वसु हस्तविशाखा आषाढा बहुला एतेभ्यः इत्यर्थः। समीचीनम्। अग्रे अर्थः पश्यन्तु। एभ्यः नक्षत्रवाचिभ्यः परस्य जातार्थप्रत्ययस्य। जातार्थः इति अर्थः कुतः लब्धः? तत्र व्याख्याता कथयति। किं कथयति पश्यन्तु। प्रकरणलभ्यमिदं, नाम तत्र जातः इत्यस्य प्रकरणं प्रचलति, अतः तस्मादयमर्थः लभ्यते। नाम जातार्थप्रत्ययस्य लुक् स्यात्, नाम लुक् भवति एतेभ्यः नक्षत्रवाचिभ्यः शब्देभ्यः। नक्षत्रवाचकाः एते शब्दाः सर्वेपि वर्तन्ते, अतः नक्षत्रवाचिभ्यः इत्युक्तम्। अनुवर्तनात् नक्षत्रवाचिभ्यः इति अर्थः लभ्यते इति तु नास्ति। समीचीनम्। अग्रे कथयति व्याख्याता। पश्यन्तु। स्वातिशब्दः ह्रस्वान्तः इति कैयटहरदत्तौ सूत्रे स्वातिशब्दः ह्रस्वान्तः वर्तते। तथैव दृश्यते चापि सूत्रे। अन्यत्र दीर्घः अस्ति वा न वा न ज्ञायते, परन्तु प्रकृतसूत्रे तु स्वातिशब्दः ह्रस्वान्त एव दृश्यमानः वर्तते, न इकारान्तः इति कैयटेन हरदत्तेन च उच्यते। कथयति दीर्घान्तः इति अतसातत्यगमने इति धातौ माधवः। एवमेव अतसातत्यगमने इत्यत्र माधवः, माधवीयधातुवृत्तौ इति धातुवृत्ति इति कश्चन ग्रन्थः प्रसिद्धः। तस्मिन् ग्रन्थे माधवाचार्यः कथयति प्रकृते स्वातिशब्दः दीर्घान्तः स्वाती इति वर्तते इति तस्य अभिमतं। परन्तु माधवापेक्षया व्याकरणनये कैयटहरदत्तयोः प्रामाण्यं प्राधान्यं वा च अधिकं भवति। नैव माधवाचार्योऽपि तत्र तस्य का युक्तिः तत्तु तत्रैव द्रष्टव्यं। सः अप्रामाणिकः इति न उच्यते, आदौ तस्य युक्तिः ज्ञेया भवतु। अपि च पाठः कथं लभ्यमानः वर्तते, अष्टाध्याय्याः, तत्सर्वमपि अस्माभिः तत्र अवधेयं भवति। एवं किल। लुक् स्यात् इत्युक्तम्। समीचीनम्। अस्माभिः उदाहरणानि बहूनि साधनीयानि सन्ति, परन्तु उदाहरणेषु प्रवेशात् पूर्वं तत्र अन्यापि काचित् व्यवस्था विशिष्टा अस्माभिः प्रकृते पठनीया वर्तते। सूत्रं यत् पठितं तस्य सूत्रस्य अर्थं बुद्धौ स्थापयन्तु। उदाहरणस्य सिद्धिम् अग्रिमं सूत्रं पठित्वा अग्रिमस्य सूत्रस्य अर्थं च विज्ञाय अग्रे करिष्यामः। तत्र सूत्रमस्ति अग्रे लुक् तद्धितलुकि इति। तत्र लुक् इति प्रथमान्तं भवति पदं, तद्धितलुकि इति सप्तम्यन्तं भवति पदं। तद्धितलुकि इत्यत्र विग्रहः ज्ञेयः, समासः अस्ति, अतः तद्धितस्य लुक् तद्धितलुकु तस्मिन् तद्धितलुकि एवं रीत्या। अस्तु, तर्हि तत्र लुक् इति प्रथमान्तं पदं भवति। क्षन्तव्यः, तत्तु उक्तमेव। किं किम् अनुवर्तते तद् द्रष्टव्यं। पश्यन्तु, क्व स्मः? प्रथमाध्यायस्य द्वितीयपादे स्मः। इदं सूत्रं तत्र वर्तते, तत्र गतवन्तः स्मः वयम् इत्यर्थः। ऊनपञ्चाशं सूत्रम्, इतः पूर्वं तत्र गोस्त्रियोरुपसर्जनस्य इति सूत्रं पठ्यते। तस्मात् सूत्रात् गोस्त्रियोः इति यत् पदं तस्मिन् सूत्रे वर्तते, तस्मात् सूत्रात्
स्त्रियाः इति अनुवर्तते, अपि च उपसर्जनस्य इत्यस्यापि अनुवर्तनं भवति। एवं किल व्याख्याता किं कथयति तत् पश्यामः। प्रथमस्य द्वितीये इदं सूत्रं नाम प्रथमस्य अध्यायस्य द्वितीये पादे इदं सूत्रं भवति इति। उपसर्जनस्त्रीप्रत्ययस्येति सूत्रार्थः खलु कृतः। तद्धितलुकि सति नाम तद्धित लुक् यदा जातः भवति तदा उपसर्जनस्त्रीप्रत्ययस्य लुक् स्यात्, नाम उपसर्जनभूतः यः स्त्रीप्रत्ययः वर्तते तस्य स्त्रीप्रत्ययस्य लुक् भवति इति तत्र उक्तम्। समीचीनं। तर्हि अयमर्थः कुतः लब्धः? तत्र व्याख्याता कथयन् अस्ति गोस्त्रियोरुपसर्जनस्य इत्यतस्तदनुवृत्तेरिति भावः, नाम ततः इदं सर्वमपि अनुवर्तते इत्यर्थः। समीचीनं। ततः तर्हि अस्माभिः ज्ञातं यत् स्त्रीप्रत्ययस्य उपसर्जनभूतस्य लुक् एतेन सूत्रेण भवति। सम्यक्। इदानीम् उदाहरणेषु प्रवेशः कर्तव्यः वर्तते, नाम यत् सूत्रद्वयम् अस्माभिः पठितं तस्य च अर्थः अपि यः ज्ञातः सूत्रद्वयस्यापि तत् मनसि कृत्य उदाहरणे प्रवेष्टव्यं वर्तते। शब्दाः तु गतसूत्रे पठिताः वर्तन्ते, तेभ्यः यः प्रत्ययः विधीयते भवति जातार्थे तस्य च लुक् गतसूत्रेण विधास्यते। तस्मिन् लुकि सति स्त्रीप्रत्ययस्यापि लुक् तद्धितलुक् इत्यनेन सूत्रेण विधास्यते। सम्यक्। अतः उचितम् अवसरं दृष्ट्वा प्रकृते प्रथमाध्यायस्य सूत्रम् अत्र पठितवान् ग्रन्थकारः। सम्यक्। तत्रोच्यते आम् उदाहरणं श्रविष्ठासु जातः श्रविष्ठः इति। एवं खलु। तर्हि तत्र श्रविष्ठा इति सप्तम्यन्तात् तत्र जातः इत्यस्मिन् अर्थे सन्धिवेला द्विदुनक्षत्रेभ्योऽण् इत्यस्मात् सूत्रात् अण् इति प्रत्ययः भवति। नक्षत्रवाचकः खलु एते सर्वेपि शब्दाः, अतः नक्षत्रेभ्योऽण् नाम सन्धिवेला द्विदुनक्षत्रेभ्योऽण् इत्यनेन सूत्रेण तत्र जातः इत्यस्मिन् अर्थे अण् इति प्रत्ययः विधेयः। अस्य अणः शविष्ठा फल्गुन्यनुराधः स्वातितिष्य पुनर्वसु हस्तविशाखाषाढः बहुला लुक् इत्यनेन सूत्रेण लुक् विधीयते। समीचीनं। तत्र शविष्ठा इत्येव अवशिष्यते, नाम यः अणविहितः तस्य तु लुक् जातः, अतः शविष्ठा इत्यस्य एव शेषः तत्र भवति। सम्यक्। किम तर्हि शविष्ठा इत्यत्र यः स्त्रीप्रत्ययः वर्तते आ इति, तस्य लुक् तद्धितलुकि इत्यनेन लोपः भवति, अतः शविष्ठा इति लभ्यते। तस्मात् सुप्रत्ययः सस्य रुत्वे विसर्गे सति श्रविष्ठः इति रूपं तत्र लभ्यते। सम्यक्। तदेव अग्रे कथति ऋत्वणो लुकि स्त्रीप्रत्ययस्य निवृत्तिः, परन्तु ऋत्वण नास्ति अत्र। प्रकृतिर्नक्षत्राण इति वक्तव्यं वस्तुतः। यतः शविष्ठा इति नक्षत्रस्य खलु नाम, अतः नक्षत्राण इति वक्तव्यं। सिन्धुवेला द्विदुनक्षत्रेभ्योऽण् इति उच्यते, अतः व्याख्यात्रा यदुक्तं ऋत्वणो लुकि इति तु न युज्यते इति मम भाति। नक्षत्राणो लुकि इति वक्तव्यम्। एवं खलु। स्त्रीप्रत्ययस्य निवृत्तिः केन? लुक् तद्धितलुकि इत्यनेन। अग्रे कथयति लुक् तद्धितलुकि इत्यत्र अप्रधानमेव उपसर्जनं। तत्र उपसर्जनमिति अनुवर्तते खलु, तस्य अर्थः कः? अप्रधानम् इत्येव अर्थः तस्य वर्तते। नाम न तु शास्त्रीयं, नाम शास्त्रीयं किं तत्र विधीयते? प्रथमानिर्दिष्टं समास उपसर्जनम् इति उच्यते खलु, तन्न।
कुतः कथयति असम्भवात् इति। नाम प्रथमानिर्दिष्टत्वं प्रकृते नास्ति, अतः कृत्वा असम्भवो भवति। अतः कृत्वा एव प्रकृतशास्त्रीयं न गृह्यते, परन्तु अप्रधानम् इति एव उपसर्जनत्वम् अत्र गृह्यते इति। सम्यक्। तच्च अस्माभिः गोस्त्रियोरुपसर्जनस्य इत्यत्र वा अपि च अनुपसर्जनात् इति स्त्रीप्रत्ययप्रकरणे च अधिकारः यः क्रियते तत्र च उपसर्जनम् इत्यस्य अनुपसर्जनम् इत्यस्य वा अर्थः अस्माभिः तत्र तत्र स्पष्टतया दृष्टः एव अस्ति। सम्यक् भवतु। नाम एतां स्पष्टतां विधाय उदाहरणान्तरे अधुना प्रविशति। किं कथयति पश्यन्तु। फल्गुन इति तस्य विग्रहं प्रदर्शयति। फल्गुन्योः जातः इति इत्यस्मिन् अर्थे फल्गुनी इति सप्तम्यन्तात् तदेव अणप्रत्ययः यथा पूर्वमुक्तः सन्धिवेलाद् ऋतुनक्षत्रेभ्योऽण तत्र जातः इत्यस्मिन् अर्थे कथयति। अणो लुकि स्त्रीप्रत्यये निवृत्तिः। नाम फल्गुनी अण अणः लुक् केन शपिष्ठः फल्गुन्यनुराधः तिष्य पुनर्वसु हस्तविशाखाषाढः बहुला लुक्। सम्यक्। स्त्रीप्रत्ययस्य निवृत्तिः केन लुक् तद्धित् लुकि इत्यनेन स्त्रीप्रत्ययोऽपि लुप्यते। तर्हि किमवशिष्यते? फल्गुन सुप्रत्ययः सस्य ऋत्विसर्गे सति फल्गुनः इति रूपं सिद्धं भवति। मूले अग्रे उक्तवान् इत्यादि। इत्यादि इत्यनेन शब्देन अन्येऽपि शब्दाः ये गृहीताः तेभ्यः अपि उदाहरणम् अस्माभिः अवगन्तव्यम्। अन्ये के सन्ति? शविष्ठः इति एकं फल्गुनः, शविष्ठः इति एकं फल्गुनः इति द्वितीयं च रूपं साधितम्। अन्ये शब्दाः तत्र अनुराधः, एवं खलु, स्वाति, तिष्य, पुनर्वसु, हस्त, विशाखा, आषाढः, बहुला, एते तत्र इतोपि 8 शब्दाः वर्तन्ते। आहत्य 10 शब्दाः अत्र परिगणिताः वर्तन्ते, एवं किल। तर्हि अन्येषाम् उदाहरणानि मूले तु नोक्तानि, एतेन उच्यमानानि सन्ति। एतेन नाम व्याख्यात्रा उच्यमानानि सन्ति। पश्यन्तु किं कथयति। अग्रिमः शब्दः कः? अनुराधः शब्दः खलु दृश्यते। तत्र कथयति अनुराधासु जातः अनुराधः इति। एवं किल। कथयति नक्षत्राणो लुकि स्त्रीप्रत्ययनिवृत्तिः एवमग्रेऽपि इति। नाम स्त्रीप्रत्ययनिवृत्तिः भवति। तर्हि अनुराधः सुप् अण् सन्धिवेलाद् ऋतुनक्षत्रेभ्यो अण् इत्यनेन एव अण् पूर्वं यथा तद्वदेव शब्दानामेव परिवर्तनम्, अन्यत् सर्वमपि कार्यं प्राग्वदेव। तर्हि अनुराधः ततः तत्र अण् प्रत्ययः तस्य लुक् शविष्ठः फाल्गुनिराधः इत्यनेन लुक् तद्धित् लुक् इत्यनेन स्त्रीप्रत्ययस्यापि निवृत्तिः अनुराधः इति लभ्यते। तर्हि तस्मिन् नक्षत्रे यः जातः अथवा अनुराधासु यः जातः सः अनुराधः इति भवति। सम्यक्। अग्रे कथयति अनुराधान् हविषा वर्धयन्तः इत्यादौ छान्दसं पुंस्त्वम् इति। एवं खलु अनुराधान् इति उच्यते किल। अनुराधान् हविषा वर्धयन्तः, तत्र तु छान्दसं नाम वैदिकं पुंस्त्वं, नाम वेदत्वात् तत्र पुंस्त्वं वर्तते। नाम तत्र नक्षत्रवाचः वाचकः अनुराधान् इति रामान् इति वत् प्रयुक्तः शब्दः बहुवचनान्तः। तत्र तु पुंस्त्वं छान्दसत्वात् संसाध्यम् इति। परन्तु तत्र प्रसङ्गः कः इति तु द्रष्टव्यम्। अनुराधान् हविषान् वर्धयन्तः इति। नाम अनुराधः नक्षत्रं यद् वर्तते, नक्षत्रविशेषाः ये वर्तन्ते तान् हविषा वर्धयन्तः इति इत्यादिषु। तर्हि नाम व्याख्यातुः विवरणेन अत्र किं ज्ञायते? नाम अनुराधः इति शब्दः प्रकृते अनुराधान् इति यत् प्रयुक्तं तद् नक्षत्रार्थमेव प्रयुक्तं, न तु तेषु नक्षत्रेषु नाम अनुराधासु यः जातः तदर्थे न प्रयुक्तः वर्तते अनुराधान् इति।
इति व्याख्यातुः अभिमतं। यद्यपि अनुराधासु जातः अनुराधः तस्य बहुवचने अनुराधान् इति भवितुम् अर्हत्येव किल। परन्तु अनुराधान् इति वाचकः एषः शब्दः पुंसि अपि वेदे नाम वैदिकत्वात् तत्र श्रूयते। नाम छान्दसप्रयोगत्वात् वेदे तत्र पुंसि अपि श्रूयते इति कथयति। सम्यक्। अग्रिमः शब्दः कः अस्ति मूले सूत्रे शविष्ठा फल्गुनी इत्यत्र स्वाति। तस्य उदाहरणं कथयति अग्रे किम् स्वात्यां जातः स्वातिः इति कथयति। एवं खलु। तर्हि तत्र आम् तत्र स्वात्यां जातः इति विग्रहे स्वाति इति शब्दात् नक्षत्राण अर्थात् सिन्धुवेला ऋतुनक्षत्रेभ्योः इत्यनेन अण तस्य लुक् तद्धित् न तस्य शविष्ठा फल्गुन्युराधः इत्यनेन लुक् भवति। एवं खलु। प्रकृते लुक् तद्धित् लुक् इत्यस्य प्रसङ्गः नास्ति। यतः स्त्रीप्रत्ययः अत्र नास्ति। एषः स्वात् इति शब्दः स्वाभाव्येनैव स्त्रियां वर्तते। मानव उपसर्जन स्त्रीप्रत्ययस्य इति उक्तम्। यद्यपि स्वात् इति शब्दः प्रायः तिन् प्रत्ययद्वारा निर्मातुं शक्यः इति भाति। मानव तत्र स्व इति उपपदत्वात् अत् धातोः इम् इति औणादिकः प्रत्ययः तत्र उच्यते एकेन कोशकारेण। तर्हि औणादिकश्चेत् तर्हि तु स्त्रीप्रत्ययः अत्र न स्यात् इत्येव वक्तव्यम्। अतः एव स्त्रीप्रत्ययस्य निवृत्तिः न भवति। अन्यथा क्तिन् यदि स्यात् तर्हि क्तिन् प्रत्ययस्तु स्त्रीप्रत्ययः स्त्रियां विधीयते किल। अतः क्तिनः एव निवृत्तिः स्यात्। अत एव अत्र निवृत्तिः न भवति। स्वातिः इति तथैव तिष्ठति। कुतः प्रकृते स्त्रीप्रत्ययान्तत्वस्य अभावात् इति। एवं किल। एवमेव अग्रे कः शब्दः वर्तते तत्र तिष्य शविष्ठा फल्गुन्यनुराधः स्वाति तिष्य। तस्य कथं विग्रहः व्याख्यात्रा किम् उच्यते वा तिष्ये जातः तिष्यः। अत्रापि स्त्रीप्रत्ययः नास्ति इति कृत्वा लुक् तद्धित् लुकि इत्यस्य प्रसङ्गः नास्ति। तिष्यशब्दात् नक्षत्राण विधीयते तत्र जातः इत्यस्मिन् अर्थे तस्य लोपः भवति। तिष्यः तिष्य सुप्रत्यये सति तिष्यः इत्येव सिद्धं भवति। सम्यक्। अग्रे सूत्रे वर्तते पुनर्वसु इति शब्दः। तत्र विग्रहः कथं पुनर्वस्वोः जातः कः भवति पुनर्वसुः इति भवति। तर्हि पुनर्वसु इति सप्तम्यन्तात् नक्षत्राण यः विधीयते तस्य लोपः भवति। पुनर्वसु सु सस्य ऋत्वे विसर्गे सति पुनर्वसुः इति रूपं सिद्धं भवति। सम्यक्। ततः हस्ते जातः हस्तः। अत्रापि स्त्रीप्रत्ययस्य लुक् प्रसङ्गः नास्ति। हस्ते जातः हस्तः हस्तशब्दात् तत्र अणप्रत्ययः तत्र जातार्थे भवति तस्य लुक् भवति हस्तः इत्येव रूपं भवति। अग्रे वर्तते विशाखा शब्दः सूत्रे। विशाखायां जातः विशाखः तावदेव। अथवा विशाखयोः जातः नक्षत्रद्वयस्य न व्यवहारः तथा विशाखः इति। विशाखयोः जातः विशाखः। तत्रापि सप्तम्यन्तात् नक्षत्राणयः तस्य लोपः भवति विशाखः इत्येव भवति। अषाढः सुजातः अषाढः अषाढः इति शब्दः अग्रिमः वर्तते। सम्यक्। तत्र जातार्थे यः अणविहितः तस्य लुक् भवति। अतः अषाढः सुजातः सः अषाढः भवति। एवं खलु। अग्रे वर्तते बहुला सुजातः बहुलः। एवं खलु। कृत्तिकानक्षत्रस्य नामान्तरं भवति किं बहुल इति बहुला इति। बहुला सुजाता नैव बहुलायां जातः एतेन तु बहुवचनान्ततया उच्यमानं वर्तते व्याख्यात्रा। बहुला सुजातः बहुलः
इदमपि कृत्तिकानक्षत्रवाचकं पदं भवति। अतः तत्र बहुल इति शब्दः नाम बहुला इत्यस्मात् आम् अत्र स्त्रियाम् अस्ति बहुला इति। बहुला इत्यस्मात् नक्षत्राणां भवति, तस्य शविष्ठा फल्गुन्योनुराधः इत्यनेन सूत्रेण लुक् भवति, बहुला इति लभ्यते। लुक् तद्धित् लुक् इत्यनेन सूत्रेण च स्त्रीप्रत्ययस्य टापः निवृत्तिः भवति, तस्यापि लुक् भवति। अतः बहुल सुप्रत्ययः सस्य ऋत्वे विसर्गे सति बहुला इति सिद्ध्यति। सम्यक्। अग्रे अत्र वार्तिकं पठ्यमानम् अस्ति अधुना। तच्च वार्तिकं भवति एवं: चित्रा रेवती रोहिणीभ्यः स्त्रियामुपसङ्ख्यानम् इति। चित्रा च रेवती च पदच्छेदः चित्रा रेवती रोहिणीभ्यः इति पञ्चमी विभक्तेः बहुवचनं भवति। चित्रा च रेवती च रोहिणी च चित्रा रेवती रोहिण्यः ताभ्यः चित्रा रेवती रोहिणीभ्यः एवं रीत्या विग्रहः ज्ञेयः। अत्र स्त्रियाम् इति सप्तमी विभक्तेः एकवचनम्, उपसङ्ख्यानम् इति प्रथमान्तम्। सम्यक्। वार्तिकमिदम् अस्य अर्थः ज्ञेयः। व्याख्याता कथयति: चित्रादिभ्यः परस्य, चित्रादयः त्रयः ये वार्तिके पठिताः शब्दाः, चित्रा इति रेवती इति रोहिणी इति च, परस्य चित्रादिभ्यः परस्य स्त्रीरूपजातार्थकप्रत्ययस्य लुगित्यर्थः इति। एवं खलु? स्त्रीत्वविवक्षायां जाताद्यर्थे यः प्रत्ययः विहितः तस्य प्रत्ययस्य लुक् भवति इत्यर्थः। उदाहरणे इतोपि स्फुटः भविष्यति वार्तिकस्य अर्थः प्रयोजनं च। रेवती रोहिणी इति मूले उच्यते किमपि। अस्तु, तत्पश्चात् आदौ तत्र उदाहरणं यदा आरब्धं वर्तते तत् पश्यामः। किं कथयति? चित्रायां जाता चित्रा, एवं खलु? एतेन सूत्रेण लुग् उच्यमानः वर्तते खलु एतेषां, नाम एतेभ्यः विहितस्यापि तत्र जातः इत्यस्मिन् अर्थे विहितस्यापि अणः लुक् भवति। कुतः? एतन्नक्षत्रत्रयं किं चित्रा रेवती रोहिणी सूत्रेण पठितम् अस्ति। कस्मिन् सूत्रे? शविष्ठा फल्गुन्यनुराधः स्वातिथिश पुनर्वसु हस्तविशाखाषाढः लुक्। अस्मिन् सूत्रे न तु चित्रा वर्तते, न च रेवती वर्तते, न च रोहिणी इति त्रयमपि नक्षत्रवाचकं पदं तत्र न पठितं वर्तते। समीचीनम्। अतः इदं वार्तिकम् आरब्धं वर्तते इति तु एकः विषयः स्पष्टः कर्तव्यः। समीचीनम्। तत्र चित्रायां जाता चित्रा इति उदाहृतं खलु। चित्रेति मूले उक्तं खलु, चित्रे चित्रायां जाता चित्रा। तर्हि तत्र चित्रायां जाता इति विग्रहे चित्रा इति सप्तम्यन्तात् चित्रा रेवती रोहिणीभ्यः स्त्रियाम् उपसङ्ख्यानम् इत्यनेन सूत्रेण तत्र यः चित्रा इति सप्तम्यन्तात् जातार्थे अणप्रत्ययः विहितः केन? सिन्धुवेलात् दृढनक्षत्रेभ्योऽण् इत्यनेन, तस्य अणः लुक् अनेन वार्तिकेन भवति, चित्रा इति अवशिष्यते। सम्यक्। तत्र लुक् तद्धित् लुकि इत्यनेन स्त्रीप्रत्ययस्य लुक् भवति, चित्रा इति अवशिष्यते। पुनः स्त्रीत्वविवक्षायाम् अजाद्यतष्टाव् इत्यनेन टाप् प्रत्ययः विधीयते, चित्रा इति रूपं सिद्धं भवति। एवं खलु? सुप्रत्ययः भवति, तस्य हल्ङ्यादिनासोर्लोपे सति चित्रा इति रूपम् अस्माकं पुरतः लभ्यते। एवं किल? एवमेव गते उदाहरणेपि शविष्ठासु जातः
फल्गुन्यां जातः, तत्र जातः इत्येव आवश्यकं नास्ति, जाता इत्यपि भवितुम् अर्हति। तर्हि लुक्तद्धिलुक् इत्यस्य प्रवृत्तिः भविष्यति, परन्तु स्त्रीत्वविवक्षायां पुनः तत्र स्त्रीप्रत्ययः भवितुम् अर्हति। शविष्ठा अदन्तत्वात् टाप्, फल्गुनी अथवा फल्गुना इति अदन्तत्वात् टाप् तत्रापि वक्तुं शक्यते। एवं यथा अत्र नाम यथा अत्र चित्रा इति साधितं तद्वदेव तत्रापि गतेषु उदाहरणेषु स्त्रीलिङ्गे अपि व्यवस्था ज्ञेया इति। एवं खलु। अग्रे उच्यते चित्रादिभ्यः परस्य स्त्री, अस्तु, रेवतिरोहिणी इति मूले पश्यन्तु। किं कथयति? रेवती रोहिणी आभ्यां लुक्तद्धितुलुकि इति लुकि लुकि कृते एतावत् पर्यन्तम् आगच्छामः। कथं विग्रहः? रेवत्यां जातः रोहिण्यां वा जातः, जाता इत्यस्मिन् अर्थे। एवं खलु। तत्र रेवती रोहिणी इति आभ्यां सप्तम्यन्ताभ्यां सन्धिवेलाद्ऋतुनक्षत्रेभ्यो इत्यनेन नक्षत्राणं भवति। तत्र जातः इत्यस्मिन् अर्थे रेवती अण् रोहिणी अण्, एवं खलु। तयोः नाम तस्य अणः, उभाभ्यां विहितस्य अणः चित्रारेवतिरोहिणीभ्यः स्त्रियामुपसङ्ख्यानम् इत्यनेन सूत्रेण लुक् भवति, रेवती रोहिणी इत्येव अवशिष्यते। ततः मूले पश्यन्तु, लुक् तद्धित् लुक् इति लुकि कृते, लुक् तद्धित् लुक् इत्यनेन लुक् भवति। किम् अवशिष्यते? रेवत रोहण लुकि कृते कथयति? पिप्पल्यादेः आकृतिगणत्वात् पुनः ङीष् इति। तत्र षिद्गौरादिभ्यश्च इति सूत्रं, तत्सूत्रपठनवेलायां स्त्रीलिङ्गे अस्माभिः गौरादिगणः पठितः। गौरादिगणे पिप्पल्यादिभ्यश्च इति अवान्तरगणः एकः पठितः वर्तते। पिप्पल्यादिगणः, तस्मादपि ङीष् भवति इत्युक्तं। स च गणः आकृतिगणः। तस्मिन् गणे तत्र अनयोः शब्दयोः, नाम लुकि सति यौ शब्दौ तत्र अवशिष्येते, रेवत रोहण रोहिण, तयोः शब्दयोः तत्र अन्तर्भावात् पुनः तत्र ङीष् प्रत्ययः एव भवति। अतः रेवती रोहिणी इत्येव रूपं सिद्धं भवति। तत्रैव व्याख्याता कथयन् अस्ति, पश्यन्तु। तत्र रेवतिरोहिणी इत्यतः अग्रे पश्यन्तु। नाम जातायां नक्षत्र, नाम रेवत्यां जाता रोहिण्यां जाता स्त्रीत्वे खलु अस्माभिः विचारः क्रियमाणः वर्तते। नक्षत्राणो लुकि, नाम सिन्धुवेलादृतुनक्षत्रेभ्यो इत्यनेन विहितः यः अणः तस्य लुकि सति प्रकृतेर्गौरादिस्त्रीप्रत्ययनिवृत्तौ, एवं खलु। केन? लुक् तद्धित् लुकि इत्यनेन षिद्गौरादिभ्यश्च इत्यनेन यः ङीष् श्रूयमाणः वर्तते, क्व? रेवती इत्यत्र, रोहिणी इत्यत्र, तस्य प्रत्ययस्य निवृत्तौ, नाम तस्य निवृत्तिः जायते। निवृत्तौ सत्यां जातार्थगतस्त्रीत्वे पुनः ङीष् इति। नाम जातार्थगतस्त्री, नाम जाता इत्यस्मिन् अर्थे खलु स्त्रीत्वमपेक्षितं, तत्र पुनः ङीष् भवति। अतः रेवत्यां जाता रेवती एव भवति, रोहिण्यां जाता रोहिणी एव भवति। एवं खलु। अग्रे उच्यते, ननु रेवतीनक्षत्रे रोहिणीनक्षत्रे तत्र उच्यते, तत्र गणपाठं भवन्तः पश्यन्ति, यदि गौरादिगणपाठं पुनः पश्यन्ति, यश्च गणपाठः स्त्रीप्रत्ययप्रकरणे पठितः, तत्र रेवतीनक्षत्रे रोहिणीनक्षत्रे इति गौरादौ पाठात् इह जातार्थवृत्तिभ्यां कथं ङीष्? एवं खलु। नक्षत्रार्थे तत्र ङीष् प्रत्ययः विहितः भवति, तस्य तु प्रकृते लुक् जातः वर्तते। तर्हि पुनः
लुकः परं कथम् अत्र ङीष् नाम लुकः अनन्तरम् उभयत्र का स्थितिः अवशिष्टा भवति रेवत रोहिण इति तर्हि कथं ङीष् प्रत्ययः प्रकृते भवति अतः किमाह आभ्याम् इति मूले उक्तं खलु नाम रेवती रोहिणी आभ्यां लुकुतद्धिति लुकी इति लुकी कृते पिप्पल्यादेः आकृतिगणत्वात् पुनः ङीष् इति नाम रेवती रोहिणी शब्दाभ्याम् इत्यर्थः इति परस्य स्त्रीत्वविशिष्टजातार्थप्रत्ययस्य इत्यर्थः आकृतिगणत्वात् आभ्याम् अणयः वर्तते ताभ्यां तदेव तस्य अणः लुकि सति लुक्तद्धित् लुकि इत्यनेन लुकि कृते नाम ङीषः एकवारं लुक् जातः भवति लुकि कृते आकृतिगणत्वात् नाम पिप्पल्यादिगणः तत्र एकः अन्तः अवान्तरगणः पठितः गौरादिगणे सः आकृतिगणः तस्य आकृतिगणत्वात् अनयोः शब्दयोः पुनः तत्र अन्तर्भावः मन्यते आकृतिगणत्वात् उच्यते स्त्रीविशिष्टजातार्थवृत्त्योः अनयोः पिप्पल्यादौ निवेशे नाम कृतस्त्रीप्रत्ययान्तलोपयोः कयोः रेवतरोहिण इत्यनयोः पिप्पल्यादौ निवेशे नाम पिप्पल्यादिगणे अनयोः निवेशः मन्यते नाम तस्मिन् निवेशे भाष्योदाहरणमेव प्रमाणं नाम कश्चन पृच्छेत् किं भोः कथं पिप्पल्यादिगणे नाम गौरादिगणे पठितः अवान्तरगणः पिप्पल्यादिगणः तस्मिन् पिप्पल्यादिगणे अन्तर्भावानन्तरं प्रकृते बहुद्भिः ङीष् इति उच्यते पिप्पल्यादिगणे अन्तर्भावं कृत्वा तत्र मानं किं नाम पिप्पल्यादिगणे अनयोः शब्दयोः साक्षात् अदृश्यमानयोः अपि अन्तर्भावः यः क्रियमाणः अस्ति भवद्भिः तत्र मानं किं प्रमाणं किं नाम भाष्योदाहरणमेव प्रमाणं नाम भाष्ये तथा उदाहृतं वर्तते भोः अतः तदेव प्रमाणम् अत्र भवति इति एवं खलु अतः रेवत्यां जातः रेवती इत्येव रेवत्यां जाता रेवती इत्येव भवति रोहिण्यां जाता रोहिणी इत्येव भवति अपि च लुक् तद्धित् लुक् इत्यनेन एकवारं यदा षिद्गौरादिभ्यश्च इत्यनेन विहितस्य नाम मूलशब्दस्य ङीषः निवृत्तिः कृता तदा पुनः षिद्गौरादिभ्यश्च इत्यनेन ङीषः प्रवृत्तिः प्रकृते भवितुं नार्हति एवं खलु यतः तत्र तु नक्षत्रार्थे एव ङीष् उक्तः वर्तते अधुना नक्षत्रार्थे ङीष् न उच्यते अधुना तु तस्मिन् नक्षत्रे जाता इत्यर्थे अग्रे स्त्रीप्रत्ययः वक्तव्यः वर्तते यतः तस्मिन् गणे किमुक्तं रेवती नक्षत्रे रोहिणी नक्षत्रे नाम रेवतीशब्दे ङीष् रोहिणीशब्दे च ङीष् नक्षत्रार्थे गम्यमाने भवति इति अतः गौरादिगणपाठसामर्थ्यात् इदानीं पुनः ङीष् भवितुं नार्हति यतः सः ङीष् तु नक्षत्रार्थे प्रकृते च नक्षत्रार्थः न साध्यमानः अस्ति अधुना तु अस्माभिः प्रकृते तस्मिन् रोहिणीनक्षत्रे अथवा रेवतीनक्षत्रे या जाता वर्तते इति अर्थः साध्यमानः वर्तते तत्रापि च ङीष् एव अभीप्सितः इष्टः सः ङीष् सिद्धः भवतु एतदर्थं काचित् युक्तिः कर्तव्या खलु अतः गौरादिगणे यः अवान्तरगणः पिप्पल्यादिगणः तस्मिन् गणे अनयोः शब्दयोः अन्तर्भावः क्रियते अतः ङीष् उच्यते एवं खलु अत्र भाष्ये इत्थम् उदाहरणम् उक्तं वर्तते तद् उदाहरणमेव प्रकृते प्रमाणं भवति इति तत्र उच्यते उक्तं खलु मूले किम् अस्तु तावदेव एतद् वार्तिकगतः विचारः अत्र सम्पन्नः भवति इदानीम् अग्रिमं वार्तिकम् अत्र पठिष्यते तच्च वार्तिकम् अस्माभिः अग्रिमे पाठे पठिष्यते अयञ्च पाठः अत्रैव सद्यः उपसंह्रियते अत्रैव मङ्गलं कुर्मः मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु शैशिकप्रकरणस्यास्य अस्माकं क्रमे तत्र 19 पाठः भवति सम्पन्नः। नमः सर्वेभ्यः श्रोतृभ्यः।